श्रीगणेशाय नमः। अथ श्री विष्णु वरदराज स्तोत्र। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृतौ काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्यौ महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृतौ काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्यौ महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृतौ काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्यौ महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृतौ काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्यौ महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृतौ काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्यौ महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी। सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो। यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवां। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवां। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवाम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाणीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः वाणीपत्यर्पितहय वपासुरभिलाधरः वरदाभयहस्ताब्जो वनमालाविराजितः शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवम्। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवां। श्रीविष्णुदेवार्पणमस्तु। श्रीमद्वरदराजेन्द्रः श्रीवत्साङ्कः शुभप्रदः। तुण्डीरमण्डलोल्लासी तापत्रयनिवारकः। सत्यव्रतक्षेत्रवासी सत्यसज्जनपोषकः। सर्गस्थित्युपसंहार कारी सुगुणवारिधिः। हरिर्हस्तिगिरीशानो हृत्प्रणवदुष्कृतः। तत्त्वरूपत्वष्टकृत काञ्चीपुरवराश्रितः। ब्रह्मारब्धाश्वमेधाख्य महामखसुपूजितः। वेदवेद्यो वेगवती वेगभीतात्मभूस्तुतः। विश्वसेतुरवेगवती सेतुरविश्वाधिको नघः। यथोक्तकारी नामाढ्यो यज्ञभृत् यज्ञरक्षकः। ब्रह्मकुण्डोत्पन्नदिव्य पुण्यकोटिविमानगः। वाणीपत्यर्पितहय वपासुरभिलाधरः। वरदाभयहस्ताब्जो वनमालाविराजितः। शङ्खचक्रलसत्पाणिः शरणागतरक्षकः। इमं स्तवं तु पापघ्नं पुरुषार्थप्रदायकं पठतां शृण्वतां भक्त्या सर्वसिद्धिर्भवेद्ध्रुवां। श्रीविष्णुदेवार्पणमस्तु।